श्री दुर्गा अष्टोत्तरशतनामावळि ॐ दुर्गायै नमः ॐ शिवायै नमः ॐ महालक्ष्म्यै नमः ॐ महागौर्यै नमः ॐ चण्डिकायै नमः ॐ सर्वज्ञायै नमः ॐ सर्वलोकेशायै नमः ॐ सर्वकर्मफलप्रदायै नमः ॐ सर्वतीर्थमयायै नमः ॐ पुण्याय नमः ॐ देवयोनयै नमः ॐ अयोनिजायै नमः ॐ भूमिजायै नमः ॐ निर्गुणायै नमः ॐ आधारशक्यै नमः ॐ अनीश्वर्यै नमः ॐ निर्गुणायै नमः ॐ निरहङ्कारायै नमः ॐ सर्वगर्वविमर्दिन्यै नमः ॐ सर्वलोकप्रियायै नमः ॐ वाण्यै नमः ॐ सर्वविद्याधिदेवतायै नमः ॐ पार्वत्यै नमः ॐ देवमात्र्यै नमः ॐ अवनीषाय नमः ॐ विन्ध्यवासिन्यै नमः ॐ तेजोवत्यै नमः ॐ महामात्र्यै नमः ॐ कोटिसूर्यसमप्रभायै नमः ॐ देवतायै नमः ॐ वह्निरूपायै नमः ॐ स्वतेजसे यै नमः ॐ वर्णरूपिण्यै नमः ॐ गुणाश्रयायै नमः ॐ गुणमध्यायै नमः ॐ गुणत्रयविवर्णितायै नमः ॐ कर्मज्ञानप्रदायै नमः ॐ कान्ताय नमः ॐ सर्वसंहारकारिण्यै नमः ॐ धर्मज्ञानायै नमः ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविवर्जितायै नमः ॐ कामाक्ष्यै नमः ॐ कामसंहत्यै नमः ॐ कामक्रोधविवर्जितायै नमः ॐ शांकर्यै नमः ॐ शाम्भव्यै नमः ॐ शान्तायै नमः ॐ चन्द्रसूर्याग्निलोचनायै नमः ॐ सुजयायै नमः ॐ भूमिष्ठायै नमः ॐ जाह्नव्यै नमः ॐ जनपूजितायै नमः ॐ शास्त्रायै नमः ॐ शास्त्रमयै नमः ॐ नित्यायै नमः ॐ शुभायै नमः ॐ चन्द्रार्थमस्तकायै नमः ॐ भारत्यै नमः ॐ भ्रामर्यै नमः ॐ कल्पायै नमः ॐ कराल्यै नमः ॐ कृष्णपिङ्गलायै ब्राह्म्यै नमः ॐ ब्राह्यै नमः ॐ नारायण्यै नमः ॐ रौद्र्यै नमः ॐ चन्द्रामृतपरिवृतायै नमः ॐ ज्येष्ठायै नमः ॐ इन्दिरायै नमः ॐ महामायायै नमः ॐ जगत्कृष्ट्यधिकारिन्यै नमः ॐ ब्रह्माण्डकोटिसंस्थानाय नमः ॐ कामिन्यै नमः ॐ कमलालयायै नमः ॐ कात्यायन्य नमः ॐ कालातीतायै नमः ॐकारसंहारकारिण्यै नमः ॐ योगनिष्ठायै नमः ॐ योगिगम्यायै नमः ॐ योगिदेव्यायै नमः ॐ तपस्विन्यै नमः ॐ ज्ञानरूपायै नमः ॐ निराकारायै नमः ॐ भक्ताभीष्टफलप्रदायै नमः ॐ भूतात्मिकायै नमः ॐ भूते मातृ्यै नमः ॐ ूतधारिण्यै नमः ॐ स्वथायै नमः ॐ नारीमध्यगतायै नमः ॐ शराधारादिवर्तिन्यै नमः ॐ मोहितां शुभवायै नमः ॐ शुभ्रायै नमः ॐ सूक्ष्मायै नमः ॐ मात्राय नमः ॐ निरालसायै नमः ॐ निमग्नाय नमः ॐ काशाय नमः ॐ नित्यानन्दायै नमः ॐ हरयै नमः ॐ परायै नमः ॐ सर्वज्ञानात्मिकायै नमः ॐ अनन्तायै नमः ॐ सत्यायै नमः ॐ दुर्लभरूपिण्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वगतायै नमः ॐ सर्वाभीष्टप्रदायिन्यै नमः ॐ जगन्मात्रे नमः ॐ दुर्गा अष्टोत्तरशतनामावणी